तथातो रोगानुत्पादनीयाध्यां व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः वेगान्न धारयेद्वातविण्मूत्रक्षवतृक्षुधाम् निद्राकाशश्रमश्वाजृम्भाश्रुच्छर्दिरेतसाम् अधो वातस्य रोधेन गुल्मोदावर्तरुक्लमाः वातमूत्रशकृत्सङ्गदृष्ट्यग्निवधरद्गदाः शकृतः पिण्डिकोद्वेष्टप्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विवृत्तिश्च पूर्वोक्ताश्चामया स्मृताः अङ्गभङ्गाश्मरीबस्तिमेढ्रवं क्षणवेदनाः मूत्रस्य रोधात्पूर्वे च प्रायो रोगास्तदौषधम् वर्त्यभ्यङ्गावगाहाश्च स्वेदनं बस्तिकर्म च अन्नपानं च विड्भेदि विड्रोधोत्थेषु यक्ष्मसु मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकञ्चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतच्च संज्ञितं धारणात् पुनः उद्गारस्यारुचिः कम्पो विबन्धो हृदयोरसोः आध्मानकासहिध्माश्च हिध्मावत्तत्र भेषजम् शिरोर्तियन्त्रिदौर्बल्यमन्यास्तम्भार्दितं श्रुतेः तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयच्छ्रुतिं सक्तां स्नेहस्वेदौ च शीलयेत् शोषाङ्गसादबाधिर्यसम्मोहभ्रमहृद्गदाः तृष्णाया निग्रहात्तत्र शीतः सर्वो विधिर्हितः अङ्गभङ्गारुचिग्लानिकार्ष्यशूलभ्रमाः क्षुधः तत्र योज्यं लघुस्निग्धमुष्णमल्पं च भोजनम् निद्राया मोहमूर्धाक्षिगौरवालस्य जृम्भिकाः आङ्गमर्दश्च तत्रेष्टः स्वप्नः संवाहनानि च कासस्य रोधात्तद्वृद्धिश्वासा रुचिहृदामयाः शोषे हिध्मा च कार्योऽत्र कासः सुतरां विधिः गुल्महृद्रोगसम्मोहाश्रमश्वासाद्विधारितात् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः जृम्भायाः क्षववद्रोगाः सर्वश्चानिलजिद्विधिः पीनसाक्षिशिरोहृद्रुमन्यास्तम्भारुचिभ्रमाः बाष्पतस्तत्स्वप्नो मद्यं प्रियाः कथाः विसर्पकोठकुष्ठाक्षिकण्डूपाण्ड्वामयज्वराः सकाशश्वासहृल्लासव्यङ्गश्वयथवो वमेः गण्डूषधूमानाहारारूक्षं भुक्त्वा तदुद्वमः व्यायामश्रुतिरस्य शस्तं चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते शुक्रात्तत्स्रवणं गुह्यवेदनाश्वयथुज्वराः हृद्यथा मूत्रसङ्गाङ्गभङ्गवृद्ध्यश्मषण्ढताः ताम्रचूडसुराशालिबस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरैः सिद्धं भजेत् क्षीरं प्रिया स्त्रियः तृक्षूलार्तं त्यजेत् क्षीणं विड्वमं वेगरोधिनम् रोगाः सर्वेऽपि जायन्ते वेगोदीरणधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं ये तु तान् प्रति ततश्चानेकधा प्रायः पवनो यत्प्रकुप्यति अन्नपानौषधं तस्य युञ्जीतातोऽनुलोमनम् धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्षाद्वेषमात्सर्यरागादीनां जितेन्द्रियः यतेत च यथा कालं मलानां शोधनं प्रति अत्यर्थसञ्चितास्ते हि रुद्धाः स्युर्जीवितच्छिदः दोषाः कदाचित् कुप्यन्ति जितालङ्घनपाचनैः ये तु संशोधनैः शुद्धा न तेषां पुनरुद्भवः यथाक्रमं यथा योगमत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृष्य योगांश्च कालवित् भेषजक्षपिते पथ्यमाहारैर्बृंहणं क्रमात् शालिषष्टिकगोधूममुद्गमां सघृतादिभिः हृद्यदीपनभैषज्यसंयोगादृचिपक्तिदैः साभ्यङ्गोद्वर्तनस्नाननिरूहस्नेहबस्तिभिः तथा सलभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः ये भूतविषवायवग्निक्षतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च ते स्युरागन्तवो गदाः
त्यागः प्रज्ञापराधानामिन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्यानुवर्तनम् अथर्वविहिता शान्तिः प्रतिकूलग्रहार्चनम् भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अनुत्पत्त्यै समासेन विधिरेषः प्रदर्शितः निजागन्तुविकाराणामुत्पन्नानां च शान्तये शीतोद्भवन् दोषचयं वसन्ते विशोधनं ग्रीष्मजमभ्रकाले घनात्यये वार्षिकमाशु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु नित्यं हिताहारविहारसेवी समीक्ष्यकारी विषयेष्वसक्तः दाता समः सत्यपरः क्षमावानाप्तोपसेवी च भवत्यरोगः इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने रोगानुत्पादनीयो नाम चतुर्थोऽध्यायः।